यवनव्याप्तमथुरा निर्गमानन्दविग्रहः मुचुकुन्दमहाबोध यवनप्राणदर्पहा मुचुकुन्दस्तुताशेष गुणकर्ममहोदयः फलप्रदानसन्तुष्टिर्जन्मान्तरितमोक्षदः शिवब्राह्मणवाक्याप्त जयभीतिविभावनः प्रवर्षणप्रार्थिताग्निदानपुण्यमहोत्सवः रुक्मिणीरमणकामो पिता प्रद्युम्नभावनः स्यमन्तकमणिव्याज प्राप्तजाम्बवतीपतिः सत्यभामा प्राणपतिः कालिन्दीरतिवर्धनः मित्रविन्दापति सत्या पतिवृषनिषूदनः भद्रावाञ्छितभर्ता च लक्ष्मणावरणक्षमः इन्द्रादिप्रार्थितवधन रकासुरसूदनः मुरारिपीठहन्ता च ताम्रादिप्राणहारकः षोडशस्त्रिसहस्रेश छत्रकुण्डलदानकृत् पारिजातापहरणो देवेन्द्रमदनाशकः रुक्मिणीशमसर्वस्त्री साध्यभोगरतिप्रदः रुक्मिणीपरिहासोक्ति वाक्तिरोधानकारकः पुत्रपौत्रमहाभाग्य गृहधर्मप्रवर्तकः शम्बरान्तकसत्पुत्र विवाहहतरुक्मिकः उषापरतपौत्रश्रीर्बाणबाहुनिवारकः शीतज्वरभयव्याप्त ज्वरसंस्तुतषड्गुणः शङ्करप्रतियोद्धा च द्वन्द्वयुद्धविशारदः दृगपापप्रभेता च ब्रह्मस्वगुणदोषदृक् विष्णुभक्तिविरोधैक ब्रह्मस्वविनिवारकः बलभद्राहितगुणो गोकुलप्रीतिदायकः गोपीस्नेहैकनिलयो गोपीप्राणस्थितिप्रदः वाक्यातिगामि यमुना हलाकर्षणवैभवः प्रौण्डकत्याजितस्पर्धः काशीराजविभेदनः काशीनिदाहकरणः शिवभस्मप्रदायकः द्विविधप्राणघाती च कौरवार्खर्वगर्वनूत।